ओम नमः पाणिनिकात्यायन पतंजलि शब्द विद्या संप्रदाय कर्तृभ्यो नमो हद्भ्यो गुरुभ्यो षड्भ्यो नमो नमः। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरण सिद्धांत कौमुदीयं विरच्यते। तत्र अस्माभिः एतावता के विषयाः अधीता इत्युक्ते यः पर्यन्तं यः तावत् अस्माभिः तपरस्तत्कालस्य इति सूत्रादारभ्य तत्र तपरस्तत्कालस्य इति सूत्रं नियमार्थं वा विध्यर्थं वा इति पक्षद्वयं समालोच्य तपरः इत्यत्र द्वेधा समासः भवति। तः परः यस्मात् तात्परश्च यः सः उच्चार्यमाणः समकालस्यैव संज्ञा स्यादिति द्वेधा समासस्य किमर्थं तत्र स्वीकारः इति एतदपि समालोचितं सोदाहरणं। तत्कालस्य इत्यत्र कथं विग्रहः इत्येतादृशं सर्वं प्रदर्शितं। ततः परं वृद्धिरादेच् इति सूत्रे द्विपदं वा त्रिपदं वा सूत्रमिदं तत् अनन्तरं तपरकरणम् ऐजर्थमेव न तु आकारार्थमपि इति अनन्तरम् अदेङ्गुणः इति सूत्रं गुणसंज्ञाविधायकं तत्र तपरकरणं सर्वार्थं भवति। एतत् अनन्तरं भूवादयो धातवः तत्र भूप्रभृतयः वासदर्शाश्च नाम क्रियावाचिनः भूवादयः धातुसंज्ञाः स्युः इति तद्विषये अस्माभिः दलसार्थक्यं सर्वं विचारितं। क्रियावाचिनः इति किमर्थं तत्र वक्तव्यं, भ्वादयः इति नोच्यते चेत् हिरुग् इत्यादि क्रियावाचिनाम् अव्ययानां तत्र हिरुग् इत्यादि यानि अव्ययानि सन्ति निपातानि तेषां तत्र धातुसंज्ञा भवितुमर्हति। यतः भ्वादयः इति वक्तव्यं। क्रियावाचिनः इति तु याः पश्यसि इत्यादि स्थलेषु तत्र या प्रापणे इति धातोः सादृश्यं तत्र दृश्यते। अतः तत्रापि यदि धातुसंज्ञा स्यात् नाम क्रियावाचिनः इति न पठ्यते केवलं भ्वादिगणपठितत्वे सति इति यदि उच्यते तर्हि तत्रापि धातुसंज्ञायाः अतिप्रसक्तत्वात् आतो धातोः इति आकारस्य लोपः स्यात् इति तद्वारणाय क्रियावाचिनः वक्तव्यं, परन्तु तस्य अपेक्षा नास्ति। कुतः नाम लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम् इत्यादि परिभाषया तत्र वारणं कर्तुं शक्यते चेदपि वा गतिगन्धनयोः इत्यत्र वा इति विकल्पार्थकः प्रतिपदोक्तः एव वर्तते। विकल्पार्थकः निपातः इति तस्यापि कदाचित् स्यात्। तदेव मया इतः म्यूट् क्रियमाणमेव अस्ति, तथापि कुतः इयं समस्या इति न ज्ञायते। एवञ्च तत्र वागतिगन्धनयोः इत्यत्र अतिप्रसक्तिर्भवति। नाम वागतिगन्धनयोः इति अर्थनिर्देशः वर्तते, तत् सदृश एव वा इति विकल्पार्थकः दृश्यते। तत्र क्लेशः भवेत् इत्युक्ते अर्थनिर्देशः वर्तते किल इत्युक्ते नैव अर्थनिर्देशः आधुनिकः इति कृत्वा अवश्यं तत्र अतिप्रसक्तिः भवति वा इत्यत्र। तर्हि तद्वारणाय क्रियावाचिनः इति वक्तव्यमेव इति एतादृशरीत्या अस्माभिः दलसार्थक्यं तत्र विचारितं। तस्मात् भूवादयो धातवः इति धातुसंज्ञायाः यत् सूत्रं पाणिनिना प्रणीतं तद् यथान्यासमेव अस्तु इति सर्वं तावत्पर्यन्तम् अस्माभिः अधीतम्। इदानीं तत्र हिरुग् इत्यादि अव्ययानां नाम निपातानां क्रियावाचनानां धातुसंज्ञा स्यात् इति तत्र निपातप्रसङ्गः आगतः इति हेतोः निपातसंज्ञा केन भवति इति तत्र लिङ्क् ग्रन्थस्य मया उक्तं खलु, यदा दीक्षितः किमपि आरभते तर्हि पूर्वस्य परस्य च कश्चन सम्बन्धः भवति, तद् स्वीकृत्यैव तत्र ग्रन्थस्य पङ्क्तिः अग्रे गच्छति। तर्हि प्रकृते तदेव स्वीकर्तव्यं। निपातस्य कश्चन प्रसङ्गः तत्र आगतः भूवादयो धातवः इत्यत्र अन्ते हिरुगाद्यव्ययानां निपातानां वर्जनक्रियावाचिनां
धातुसंज्ञा स्यात् तर्हि निपातसंज्ञा केन इति तत् प्रस्तावात् प्रसङ्गात् तस्य नाम तस्याः निपातसंज्ञायाः प्रस्तावम् आनयति करोति कथमित्युक्ते तत्र अधिकारसूत्रमेकमस्ति प्राग्रीश्वरान् निपाताः इति प्राग्रीश्वरान् निपाताः इति अधिकारसूत्रम् अत्र प्राक् रीश्वरात् निपाताः इति वर्तते पदच्छेदः त्रिपदात्मकं सूत्रं प्राक् रीश्वरात् निपाताः नाम रीश्वरात् प्राक् निपाताः इति अधिक्रियते अधिकारसूत्रमिदम् अधिकारसूत्रविषये भवन्तः जानन्ति पूर्वत्र सिद्धम् इत्यत्र अस्माभिः प्रतिपादितं किं स्वस्थले यद्यपि न किञ्चित् लक्ष्यं संस्करोति तथापि तदुत्तरविधिसूत्रेषु एकवाक्यतया नाम तद्विधिसूत्रैः साकम् एकवाक्यतां सम्पाद्य लक्ष्याणि संस्कर्तुं सहकरोति विधिसूत्राणाम् अतिदेशसूत्रं तत्र अधिकारसूत्रम् इति तर्हि तस्य परिष्कृतार्थोऽपि अस्माभिः उक्तः किं स्वस्थले लक्ष्यसंस्कारकवाक्यार्थबोधाजनकत्वेऽपि सोत्तरवर्ती विधिशास्त्रैकवाक्यतापन्नत्वम् अधिकारत्वम् इति उक्तम् तर्हि एतादृशमेव इदं सूत्रं भवति प्राग्रीश्वरान् निपाताः इति सूत्रमिदम् अधिकारसूत्रं प्रकृतस्थले न किञ्चित् लक्ष्यसंस्कारकवाक्यार्थं जनयति केवलं रीश्वरात् प्राक् अधिकारः भवति निपातः इत्यस्य नाम निपाताः इति संज्ञा अधिक्रियते इत्युक्तम् अनन्तरसूत्रेषु अस्य उपयोगिता वर्तते एवं किल तर्हि प्राक् रीश्वरात् निपाताः इति अस्ति तत्र पश्यन्तु रीश्वर इति रेफसहितः रेफविशिष्टं ग्रहणं तत्र वर्तते रेफसहितः यः निर्देशः वर्तते तर्हि तद्विशिष्टस्य ग्रहणं किमर्थं कर्तव्यं रेफविशिष्टस्य इत्युक्ते वस्तुतः अस्य सूत्रस्य अधिकारः कियत्पर्यन्तम् अधिरीश्वरे इति एकं सूत्रं प्रथमाध्यायस्य चतुर्थपादे इदं सूत्रं भवति प्राग्रीश्वरान् निपाताः 1456 अधिरीश्वरे इति 1497 भवति तावत्पर्यन्तम् अस्य अवधिः उच्यते अस्य सूत्रस्य अवधित्वं तावत्पर्यन्तं निर्णीयते इति अस्ति अधिरीश्वरे इति तत्र अधिरीश्वरे इति सूत्रे रीश्वर इति यद्वर्तते तस्य एकदेशस्य अनुकरणमत्र क्रियते अनुकरणमत्र क्रियते इति हेतोः अनुकरणत्वादेव तत्र नापशब्दत्वम् इति एवं यतोहि अनुकरणशब्दः रीश्वर इति अन्यथा रीश्वर इति शब्दः कुत्र वर्तते ईश्वर इति शब्दः किल भवति तर्हि रीश्वर इति शब्दः नास्ति इत्युक्ते एकदेशस्य अनुकरणं कृतम् अधिरीश्वरे इत्यत्र यद् रीश्वर इति भवति तस्य एकदेशस्य अनुकरणं कृत्वा रीश्वरात् प्राक् नाम अधिरीश्वरे इति सूत्रं यद्वर्तते ततः प्राक् निपाताः इति अधिक्रियते इत्युक्तम् किमर्थं तत्र रेफविशिष्टस्य इति प्रश्नः तथैव तिष्ठति तर्हि रेफविशिष्टस्य ग्रहणं किं सूचयति इत्युक्ते किम् एतादृशं सूत्रम् अन्यत् किमपि अस्ति वा अग्रे यत्र ईश्वर इति निर्देशः वर्तते तावत्पर्यन्तम् अस्य अवधित्वं स्यात् इति आपाद्यते इत्युक्ते ईश्वरे तोसुङ्कसुनौ इति अन्यदेकं सूत्रं तृतीय अध्याये वर्तते तृतीय अध्याये चतुर्थपादे 13तमं सूत्रं तत् 3-4-13 ईश्वरे तोसुङ्कसुनौ यदि ईश्वर शब्दस्य प्राक् ईश्वरात् निपाताः इति यदि सूत्रं स्यात् प्रागीश्वरात् निपाताः इति यदि एतादृशं सूत्रं स्यात् तर्हि तावत्पर्यन्तं तृतीयाध्यायस्य चतुर्थपादे तत्र 13 नंबर 13तमं सूत्रं तद् भवति किल तावत्पर्यन्तं
तस्य अवधित्वम् अस्ति वा इति संशयः भवति। एवम् अतः स्पष्टतायै तत्र ह्रीश्वर इति वक्तव्यं, नाम एतावत् पर्यन्तमेव अस्ति, तत्र अग्रे न गच्छति इत्युच्यते। परन्तु मीमांसाशास्त्रे एकः न्यायः वर्तते, प्रथमातिकरणे कारणाभावस्य अन्यायत्वादिति। किं तत्र प्रथमातिकरणे कारणाभावस्य अन्यायत्वात् नाम प्रथमं तावत् किम् उपतिष्ठते, कस्य सूत्रस्य उपस्थितिः आदौ भवति प्रथमतया इत्युक्ते अधिरीश्वरे सूत्रं प्रथमम् आगच्छति, ततः परम् ईश्वरेतो सुङ्कसुनो इति सूत्रं वर्तते। एवं तर्हि प्रथमस्य अतिक्रमणे अधिरीश्वरे इति सूत्रस्य अतिक्रमणे यदि कारणं किमपि नास्ति, कारणाभावः वर्तते चेत् अन्यायत्वं नाम न्यायसङ्गतं तत् नास्ति इति। तर्हि तेन न्यायेन नाम प्रबलं कारणम् अवश्यं तत्र प्रथमं त्यज्यते चेत्, प्रथमं यद् उपस्थितं तस्य त्यागः क्रियते, तस्य अतिक्रमणं क्रियते चेत् तत्र अवश्यं प्रबलेन हेतुना प्रबलेन कारणेन तत्र भाव्यम् इति। यदि कारणं किमपि नास्ति तर्हि तत् अन्याय्यम् इति, इत्युक्ते न्यायोपेतं नास्ति इत्युच्यते। तर्हि प्रकृते किमपि तादृशं कारणमस्ति वा यस्मात् हेतोः अधिरीश्वरे इति सूत्रं त्यक्त्वा ईश्वरेतो सुङ्कसुनो इति तावत्पर्यन्तम् अवधित्वं स्यादिति आपाद्य रीश्वरे इति अधिरीश्वरे इति सूत्रस्य एकदेशस्य अनुकरणं कर्तव्यम् आपतितम् इत्युक्ते तादृशः प्रबलः हेतु प्रबलं कारणं न किञ्चित् वर्तते इति। तर्हि यदा सः न्यायः आश्रीयते प्रथमाधिकरणे कारणाभावस्य अन्याय्यत्वादिति, तर्हि तन्न्यायदृष्ट्या ईश्वर इति यदि रेफरहितः निर्देशः इति सूत्रे स्यात् चेदपि दोषः नासीत्। तथापि पाणिनिना रेफविशिष्टः पाठः अत्र प्रदर्शितः इत्युक्ते किं च कारणं स्यात् इत्युक्ते स्पष्टतायै स्पष्टप्रतिपत्तये ईषदपि तत्र भ्रमः मा भूत् अध्येतॄणां, तदर्थम् इदमुच्यते। लौकिकम् उदाहरणं कथयामि तस्य। प्रथमाधिकरणे कारणाभावस्य अन्यायत्वम् इत्युक्ते इदानीं प्रथमं यदुपस्थितं तत्र द्रौपदी स्वयंवरवर्णनं भवद्भिः दृष्टमेव, धारावाहिक इत्यादि सीरियल्स् मध्ये पश्यन्ति, महाभारते पठितं च स्यात्। रघुवंशेऽपि षष्ठे सर्गे तत्र इन्दुमती स्वयंवरवर्णनम् अस्ति किल, यत्र दीपशिखा इति कालिदासेन नरेन्द्रमार्गाट्टैव प्रपेदे यं यं तत्र विवर्णभावस्य स भूमिपालः इति आरम्भः तत्र दीपशिखा इति, दीपशिखा कालिदासः इति तस्य प्रसिद्धिः आगता किल। यं यं व्यतीयाय पतिं वरास इति एकैकं त्यक्त्वा अग्रे गच्छति। तस्मिन् प्रसङ्गे इन्दुमती किं करोति, स्वयंवरे केचन तत्र स्थिताः सन्ति राजानः, तत्र प्रथमः एव यदि तस्याः अनुकूलः स्यात् इति मन्यताम्, सर्वविध आनुकूल्यं यदि तत्र तया अनुभूतं स्यात् तर्हि सा तं त्यक्त्वा अग्रे न गच्छति। एवं परन्तु तथापि सा किं करोति, एकैकं त्यक्त्वा अग्रे अग्रे गच्छति इति। अतः तत्र उच्यते, नाम लोकेपि इदानीम् अस्माकम् अभीष्टं यत्किञ्चित् प्राप्तव्यम् अस्माभिः तत् प्रथममेव उपस्थितं, तर्हि तत् त्यक्त्वा अग्रे किमर्थं गन्तव्यं। तस्य उल्लङ्घने अतिक्रमणे यदि कारणम् अस्ति चेत् अस्तु, कारणं नास्ति तर्हि तस्य त्यागः न्यायोपेतः नास्ति इति वक्तव्यम्। अत्र नरेन्द्रमार्गाट्टैव प्रवेदे यं यं व्यतीयाय तत्र श्लोकः स्मरणे आगच्छति, वक्ष्यामि। यं यं व्यतीयाय पतिं वरासा नरेन्द्रमार्गाट्टैव प्रपेदे
विवर्णभावः ससभूमिपालः इत्यादि रीत्या तत्र वर्तते। किं तत्र प्रश्नः कः? सञ्चारिणी दीपशिखेव रात्रौ यं यं व्यतीयाय पतिं वरासा। एवं तदेव इदानीम् अंकितया तत्र शेर् कृतं, तदेव इदानीं झटिति स्मरणे आगतं। सञ्चारिणी दीपशिखेव रात्रौ यं यं व्यतीयाय पतिं वरासा नरेन्द्रमार्गाट्टैव प्रपेदे विवर्णभावं ससभूमिपालः इति तद्रीत्या वर्तते। लैक् यत् मे समीपम् अस्ति तत् उल्लङ्घ्य एव अग्रे गन्तुं शक्यते इति। तदुल्लङ्घ्य एव अग्रे गन्तुं शक्यते नाम समीपे इत्युक्ते इदानीं प्रथमं यद् उपस्थितम् अस्माकं तद् द्रष्टव्यं। लोके किमपि उदाहरणम् इदानीम् आपणं प्रति भवता गतमिति मन्यताम्, तत्र भवतः कृते यद् वस्तु अपेक्षते तद्वस्तु यादृशं भवतः अपेक्षते तादृशं तत्र लब्धं तस्मिन् आपणे मार्केट् मध्ये, तर्हि तत् त्यक्त्वा पुनः नैव अग्रे इतोपि पश्यामि इत्युक्ते इदं समीचीनं नास्ति इति वा किमपि कारणं तत्र स्यात्, तदानीमेव उल्लङ्घनं वरम्। परन्तु तत्र केवलं नास्ति इतोपि पश्यामः इति मात्रम् इत्युक्ते तत् हेतुः भवति, तत् अन्यायम् इति उच्यते। एवम् अत एव प्रथमाधिकरणे कारणाभावस्य अन्यायत्वात् इत्युक्ते एवमेव तत्र उच्यते अधिरीश्वरे इत्यत्र यदि केनचित् प्रबलेन हेतुना बाधः स्यात् नाम तत्र ईश्वर इति उच्यते चेत् ईश्वरे तु सुङ्कसुनो इति तावत्पर्यन्तम् अवधिः कथञ्चित् आपद्येत एवं तदेव तर्हि तथैव भवति। अतः तस्य त्यागे नाम प्रथमस्य अतिक्रमणे कारणं किमपि अस्ति चेदेव अग्रे गन्तव्यं। तर्हि अत्र कारणं किमपि नास्ति तर्हि अधिरीश्वर इत्यत्र ईश्वर इत्यपेक्षया यदि ईश्वर इत्यपि उक्तं प्राग्रीश्वरात् इत्यपेक्षया प्रागीश्वरादिति सामान्यतया उक्तं चेदपि चिन्ता नासीत् इति अभिप्रायः व्याख्याकर्तॄणाम्। तर्हि रेफविशिष्टस्य ग्रहणं तु स्पष्टप्रतिपत्तेः इत्येव इति। अस्तु तर्हि अनया रीत्या निपाताः कियत्पर्यन्तं निपाताः इति कियत्पर्यन्तम् अधिक्रियते इत्युक्ते अधिरीश्वरे इति सूत्रात् प्राक् अधिक्रियते इत्युक्तम्। एवम् अनन्तरं निपातसंज्ञा तर्हि केषां भवति इति वक्तव्यं किल। निपातसंज्ञा केषाम् इति वक्तव्यं। तर्हि केषाम् इत्युक्ते इदानीं लिखति जादयो सत्त्वे इति। तद् इदानीं स्क्रीन् शेर् करोमि भवतां कृते। पश्यन्तु तत्र न्यायस्य स्वरूपमपि अस्ति। पश्यन्तु अधिरीश्वरे इति यद् वर्तते तत्र रीश्वर इत्यस्य तत्र एकदेशस्य अनुकरणं कृतम्। अनुकरणं कृत्वा तत्र रीश्वरादिति निर्देशः कृतः इति। अनन्तरं द्वितीयं सूत्रं भवति ईश्वरे तोसुङ्कसुनौ इति। तत्र तावत्पर्यन्तम् अवधित्वं नास्ति इति एतत् सूत्रद्वयमासीत्। नियमस्य स्वरूपम् इदमस्ति प्रथमातिकरणे कारणाभावस्य अन्याय्यत्वात् इति। नाम प्रथमस्य अधिकरणे कारणं यदि नास्ति तर्हि तत्र अतिक्रमणं क्रियते चेत् प्रथमातिक्रमणे इति अस्ति। प्रथमातिक्रमणे कारणाभावस्य अन्याय्यत्वात् इति। प्रथमस्य अतिक्रमणं यदि क्रियते तर्हि तत्र यदि कारणं नास्ति तर्हि तस्य तद् अन्याय्यत्वमेव इति उच्यते। दृष्टं किल स्क्रीन् द्वारा। प्रथमातिक्रमणे कारणाभावस्य अन्यायत्वात् इति नियमस्वरूपं भवद्भिः दृष्टं नैव दृष्टं वा? स्क्रीन् तु सम्यगेव शेर् जायमानमस्ति किल। पश्यन्तु इदमस्ति प्रथमातिक्रमणे कारणाभावस्य अन्याय्यत्वात् इति। दृष्टमिदानीं
दृष्टं किल? एवं तर्हि निपाताः इति वर्तते, निपाताः इत्यधिक्रियते इत्युक्तम्। निपातसंज्ञा केन सूत्रेण उच्यते केषाञ्च भवति इत्युक्ते इति प्रश्ने दीक्षितः सूत्रं लिखति चादयो सत्त्वे इति। सर्वेभ्यः दृश्यते, रङ्गप्रियन् महोदयः तत्र अन्येभ्यः दृश्यमानमस्ति, सर्वैः दृष्टम्। एकवारं पुनः दर्शयामि वा? अस्तु पश्यन्तु, एतदस्ति, इदानीं दृष्टं रङ्गप्रियन् महोदय? श्वेता एम के, रेवती न दृश्यते वा? दृश्यते किल? तत्र ओके, तर्हि अग्रे गच्छामः। तर्हि इदानीं भवद्भिः इदं दृष्टं। तर्हि प्राग्ग्रीश्वरान् निपाताः इत्यत्र निपाताः इति यद् अधिक्रियते ईश्वरात् प्राक्, कारणं नाम किम्? कारणं नाम यत्किमपि कारणं स्यात्। इदानीं द्वौ तत्र पुरतः स्थितौ इति मन्यताम्। प्रथमस्य कृते किमपि कार्यं दातव्यं प्रत्यासत्य, द्वितीयः अपि तत्र उपतिष्ठते, तत्र प्रथमं त्यक्त्वा अपरस्मै कार्यं दीयते चेत् तत्र किमपि कारणं, सः अस्माकं कृते न रोचते, सः समीचीनः नास्ति, कार्यं कर्तुं न शक्नोति इति किमपि कारणं स्यात्। नाम प्रथमदृष्ट्या यः उपस्थितः आदौ तत् त्यक्त्वा तस्य अतिक्रमणे अवश्यं केनचित् कारणेन भाव्यं, विना कारणं तत् त्यक्तुं न शक्यते इति इत्यर्थः तत्र वर्तते। त्यागः तस्य न शक्यते। एवञ्च निपाताः इति नाम किम् इत्युक्ते लिखति चादयो सत्त्वे इति, चादयः असत्त्वे इति द्विपदं, चादयः अनन्तरम् असत्त्वे। चादयः इत्युक्ते चः आदि येषां ते चादयः, नाम च तु वैः इति तत्र गणः वर्तते। गणपाठे ये शब्दाः, चादिगणे ये शब्दाः निर्दिष्टाः सर्वेपि अत्र अन्तर्भवन्ति। चकार प्रभृति अन्ते नाम यावन्तः शब्दाः तत्र गणे पठिताः ते सर्वेपि चादयोः सत्त्वे इति इत्यत्र नाम चादयः इत्यनेन तत्र तेषां सर्वेषां ग्रहणं भवति। अनन्तरम् असत्त्वे नाम किम्? सत्त्वं नाम द्रव्यं, लिङ्गसङ्ख्याकारकान्वितं द्रव्यम् इति। लिङ्गं संख्याकारकम् एतेषाम् अन्वयः यत्र भवति तद् द्रव्यम् इत्युच्यते, लिङ्गसङ्ख्याकारकान्वितं द्रव्यम् इति। तर्हि लिङ्गसङ्ख्याकारकान्वितं द्रव्यं नाम सत्त्वं, न सत्त्वम् असत्त्वं तस्मिन् असत्त्वे इति। सप्तमी वर्तते किल? तर्हि कथं तत्र अर्थः वर्णनीयः? चादयः असत्त्वे, तर्हि असत्त्वे विद्यमानाः चादयः निपातसंज्ञा स्युः। असत्त्वे विद्यमानाः इत्युक्ते अद्रव्यार्थे ये विद्यमानाः, अद्रव्ये विद्यमानाः, अद्रव्यार्थी इति तावत्पर्यन्तम् अर्थः वर्णनीयः। अतः अद्रव्यार्थे ये विद्यमानाः चादयः, तदेव तत्र कौमुदीकारेण लिखितं। किमित्युक्ते चादयः नाम कीदृश? अद्रव्यार्थाश्चादयः निपातसंज्ञा स्युः इति। अत्र अद्रव्यार्थाः चादयः निपातसंज्ञा स्युः इत्युक्तम्। किमर्थं तत्र अद्रव्यार्थः इत्युक्ते तत्र पश्यन्तु, लिङ्गसङ्ख्याकारकान्वयः यत्र भवति, लिङ्गसङ्ख्याकारकान्वितं द्रव्यम् इत्युच्यते किल? तर्हि लिङ्गसङ्ख्याकारकान्वितं द्रव्यम् इति यथा अत्र पश्यन्तु स्क्रीन् माध्यमेन, तत्र सत्त्वं नाम द्रव्यं, लिङ्गं संख्याकारकम्, एतत् लिङ्गसङ्ख्याकारकान्वितं द्रव्यम् इत्युच्यते। तर्हि लिङ्गसङ्ख्याकारकान्वितं द्रव्यं च तु वैः इत्यादि ये निरर्थकाः
नाम एतेषाम् अर्थाः न सन्ति, कदाचित् पादपूर्त्यर्थमेव एतेषां प्रयोगः क्रियते, विशिष्य एतेषाम् अर्थाः न सन्ति इति एतादृशाः ये सन्ति, तर्हि तत्र लिङ्गसङ्ख्याकारकादीनाम् अन्वयः भवति किल? तर्हि तेषां तत्र नास्ति, तर्हि पुनः किमर्थं तादृशं विशेषणं दातव्यम्? अद्रव्यार्थाः चादयः इति। चादयः यदा तादृशा एव सन्ति, तत्र लिङ्गं वा संख्या वा कारकं वा नान्वेति, तर्हि तादृशं नाम अद्रव्यार्थः इति किमर्थं तथा निर्देशः कर्तव्यः इत्युक्ते, तत्र लोधं तत्र पशुशब्दः एकः वर्तते, चादिगणे पठितः। पशु, पशुः इति न, पशु इति तावदेव। पशु इति शब्दः सम्यक् इत्यस्मिन् अर्थे वर्तमानं तत् सः निपातः भवति, तदव्ययम्। तदव्ययं कस्मिन् अर्थे? पशु इत्युक्ते सम्यक् इत्यस्मिन् अर्थे, सम्यक् अर्थे सः शब्दः नाम सः निपातः तत्र प्रयुज्यते। इदानीं यदि केवलं चादयः निपातसंज्ञा स्युः इत्युच्यते इति मन्यताम्, तर्हि चादिगणेषु यः पठितः पशुशब्दः तस्य यथा निपातसंज्ञा भवति, तद्वत् लोके यः पशु इति शब्दः प्रयुज्यमानः वर्तते, छागः पशु इत्यादि रीत्या तत्र पशु एनिमल् विषये किल, तर्हि पशु शब्दः यः लोके विद्यमानः सः कीदृशः? लिङ्गसंख्याकारकान्वितः सः भवति, लिङ्गसंख्याकारकान्वितः सः भवति इति तस्यापि अतिप्रसक्तिः, नाम तत्रापि अतिप्रसक्तिः स्यात्, तस्यापि निपातसंज्ञा स्यात् इति अद्रव्यार्थः इति नोच्यते। एवं नाम तत्र अतिव्याप्तिः भवति लोके विद्यमानपशुशब्दे। तत्र उदाहरणानि सन्ति, लोधं नयन्ति पशुमन्यमानाः, लोधं नयन्ति पशुमन्यमानाः, पुष्टं पशु मन्यते। एतादृशस्थलेषु पशुशब्दस्य पुष्टं पशु मन्यते इत्युक्ते पशु नाम सम्यक् इति, पुष्टं सम्यक् मन्यते इति। लोधं नयन्ति पशुमन्यमानाः, लोधं नयन्ति सम्यक् मन्यमाना इति तत्र अर्थः वर्णनीयः वस्तुतः, परन्तु असत्त्वे इति विशेषणं यदि अत्र न दीयते तर्हि लोके विद्यमानस्य पशुशब्दस्य व्यावृत्तिर्नैव भवति। कुतः इत्युक्ते चादिगणे पशुशब्दः पठितः, अत्रापि पशु इति वर्तते, तर्हि पाठसाम्यात् अस्यापि स्यात्। अद्रव्ये नाम असत्त्वे इति दलं यदि तत्र वर्तते, तत् तादृशं विशेषणं दीयते, नाम अद्रव्यार्थाः ये चादयः तेषामेव निपातसंज्ञा यथा स्यात्, तर्हि अद्रव्यार्थः अयं न भवति लोके प्रयुज्यमानः पशु। तत्र प्रयुज्यमानः यः पशुशब्दः चादिगणे पठितः सः अद्रव्यार्थः वर्तते इति तत्रैव विद्यमानस्य निपात इति संज्ञा भवति इति वार्यते। एवम् अनन्तरं सूत्रं वर्तते प्रादयः इति। प्रादयः इति सूत्रं किमुच्यते अत्र? प्रादयः इत्यत्र निपाताः इति अनुवर्तते। एवं असत्त्वे इत्यपि अनुवर्तते। तर्हि असत्त्वे नाम अद्रव्यार्थाः प्रादयस्तथा इत्युक्तम्। प्र आदि येषां ते प्रादयः इति। एवं पशु ए यत्र विसर्गः कुत्र किमुच्यते भोः? पशु तत्र विसर्गः अस्ति, तत्र पशु इति इदानीं राम इति प्रातिपदिक मकारान्तं तत्र विसर्गः अस्ति वा? नास्ति किल। तस्मिन् सन्द नाम यावता तस्य सु इति विभक्तिः न भवति तावता रामः इति राम इत्येव खलु भवति। तद्वत् अत्रापि पशु इति आनुपूर्व्येव खलु गृह्यते। आनुपूर्व्याः अस्माभिः यथा तथा राम इति अदन्तप्रातिपदिकस्य प्रातिपदिकसंज्ञा कृता, एवं रामः इत्यस्य नास्ति किल। तद्वत् पशु इति मात्रस्य पकार अकार शकार उकार इति एतादृशी अनुपूर्वी, तस्याः अनुपूर्व्याः निपातसंज्ञा भवति। अतः किं क्रियते?
तस्याः अनुपूर्व्याः निपातसंज्ञा भवति इत्युक्ते इयमानुपूर्वी यथा तत्र प्रसिद्धा चादिगणे पठिता तादृशी एव अनुपूर्वी लोकेऽपि लभ्यते। तर्हि लोके विद्यमानायाः पशु इति आनुपूर्व्याः अपि निपातसंज्ञा स्यात् तद्वारणाय द्रव्यार्थाः इति वक्तव्यम्। असत्त्वे इति किं तत् प्रश्नः कृतः खलु इति। अप्राणिनाम् अरूपिणाम् इति तत्र अर्थः नास्ति। पशु इति सम्यक् इत्यस्मिन् अर्थे वर्तते। असत्त्वे द्रव्यम् इत्युक्ते इदानीं सर्वं द्रव्यं किल। द्रव्यं नाम किम् उक्तम् अस्माभिः? लिङ्गसङ्ख्याकारकाणि। इदानीं घटः अस्ति, सः प्राणी नास्ति किल। घटः प्राणी घटः वर्तते, प्राणी अस्ति, अप्राणी इति नास्ति। रूपमिति घटस्यापि रूपं भवति। लिङ्गसङ्ख्याकारकं यत्र अन्वेति तदेव इति। अव्यत्वे सति किमस्ति तत्र? अव्ययत्वे सति सुब्लुक् कृते पशु इति। तत्र तदेव स्वरादिनिपातम् अव्ययम् इति अव्ययसंज्ञा क्रियते चेत् अव्ययादाप्सुपः इति सुब्लुक् भवति, तत् सत्यमेव। अतः निपातसंज्ञा यदा भविष्यति तदानीमेव खलु, नाम स्वरादिनिपातम् अव्ययम् अव्ययादाप्सुपः इति। आदौ अत्र निपातसंज्ञा भवति। निपातसंज्ञा इदानीं च इति वर्तते। उत्सर्गतः यदि एकवचनम् उत्सर्गतः करिष्यते इति अस्ति, तर्हि एकवचनम् उत्सर्गतः क्रियते चेत् तस्य लुक् भवति किल, अव्ययसंज्ञा भवति चेत्। एवम् अतः तत्र लिङ्गसङ्ख्याकारकान्वितम् एतत् सर्वं नान्वेति इति। अवगतम् इदानीं दीपाजी? अनन्तरं ध्रुवकुमार्जी। संख्या नाम वचनम् इति। इदानीं घटः घटौ इति, घटाः रामः रामौ रामाः इत्यादि रीत्या वर्तते। तत्र संख्या नाम वचनम्। एवं तर्हि संख्यायाः अन्वयः भवति अत्र। इदानीं चः चौ चे इति तु किमपि तादृशं नोच्यते किल। इदानीं हिरुग् इत्येव अव्ययम् इति अस्ति, तस्य निपातसंज्ञा वर्तते। स्वरादिनिपातम् अव्ययम् इति अस्ति किल। च इति निपातं, निपातः इति पृष्टं तत्र रङ्गप्रियं स्वामी महोदयेन। तत्र निपात इत्युक्ते इदानीं च इति वर्तते, तस्य निपात इति संज्ञा वर्तते। तत्र लिङ्गं वा संख्या वा कारकं किमपि न दृश्यते किल। एवं तर्हि अद्रव्यार्थाः ये प्रादयः तेपि तथा नाम निपातसंज्ञा स्युः इति। तर्हि प्रादयः अद्रव्यार्थाः निपातसंज्ञा स्युः इत्युक्तम्। अनन्तरम् उपसर्गाः क्रियायोगे गतिश्च इति एतत् सूत्रद्वयं। क्रमेण एतत् सूत्रत्रयमस्ति वस्तुतः। पश्यन्तु, आदौ चादयो सत्त्वे प्रादयः उपसर्गाः क्रियायोगे गतिश्च इति क्रमः वर्तते। तत्र अद्रव्यार्थाः चादयः निपातसंज्ञा स्युः, अद्रव्यार्थाः प्रादयस्तथा। अनन्तरम् एते एव यदा क्रियायोगे प्रयुज्यन्ते तदानीम् उपसर्गसंज्ञका भवन्ति। अव्यये एव निपातः इत्युक्ते स्वरादिनिपातम् अव्ययम् इति अस्ति किल। स्वरादिगणे ये पठिताः अनन्तरं निपाताश्च ये वर्तन्ते तेषाम् अव्यये इति संज्ञा उच्यते। एवं वर्तते। तत्र स्वरादीनां नाम स्वरादिगणपठितानां नाम स्वरप्रातः इत्यादि तत्र वर्तते इति। तेषाम् अनन्तरं निपाताः एव च वर्तन्ते, तेषाम् अव्ययमिति संज्ञा, स्वरादिनिपातम् अव्ययमिति। तर्हि अत्र इदानीं प्रादयः ये वर्तन्ते अद्रव्यार्थाः निपातसंज्ञका भवन्ति। प्रकृते यदा क्रियायोगः भवति, क्रियायोगे तु उपसर्गसंज्ञा भवति, गतिश्च इति गतिसंज्ञा अपि भवति। क्रियायोगे उपसर्गसंज्ञा गतिसंज्ञा च भवति इत्युक्तम्। तर्हि प्रादयः क्रियायोगे उपसर्गसंज्ञा स्युः गतिसंज्ञकाश्च इति। अत्र तावत् चकारेण
संज्ञाद्वयस्य समावेशः क्रियते। नाम अत्र उपसर्गत्वमपि अस्ति गतित्वमपि अस्ति। वस्तुतः तत्र यदि आकडारादेका संज्ञा इति तद् दृष्ट्या पश्यामश्चेत् कडारः कर्मधारय इत्यतः प्राग् एकस्य एकैव संज्ञा वक्तव्या या परा अनवकाशः च तर्हि एकैव संज्ञा स्यात्, परन्तु अत्र संज्ञाद्वय समावेशः क्रियते। संज्ञाविषये बाध्यबाधकभावः नास्ति इति अग्रे विचारयिष्यामः, तत्र आगमिष्यति। वस्तुतः अजन्तप्रकरणे तद् आगच्छति। एवञ्च अत्र चकारादेव तत्र समावेशः सिद्ध्यति। तर्हि उपसर्गकार्यं यत्र कर्तव्यम् उपसर्गादसमासेऽपि इत्यादि स्थलेषु नत्वम् इत्यादिकं यत् साध्यते तत्र प्रणयम् इत्यादिषु नत्वं सिद्ध्यति। अनन्तरं गतिकारक इत्यादि कार्याणि, गतिकारको पदस्य वर्तते किल, तत्र गतिश्च इति सूत्रेण निघातादिकं नाम यानि कार्याणि वर्तन्ते गतिसंज्ञा प्रयुक्तानि तानि अपि सिद्ध्यन्ति इति। एतावत् पर्यन्तम् एवम् आगतं। तर्हि चादयः बहवः सन्ति, तर्हि प्रादयः ये सन्ति ते न्यूनाः, किञ्च उपसर्गसंज्ञा अपि कृता। तर्हि के ते प्रादयः इति झटिति प्रश्नः भवति मनसि। ओहो, प्रादयः येषाम् उपसर्गसंज्ञा भवति गतिसंज्ञा च भवति, के ते इत्युक्ते तेषाम् इदानीं निर्देशः अत्र नाम पाठः अत्र क्रियते। 22 एते भवन्ति, 22 उपसर्गाः इत्युच्यन्ते। कथं? प्र प्र परा अप सम अनु अव निस् निर दुस् दुर् वि आङ्नि अधि अपि अति सु उत् अभि प्रति परि उप एते प्रादयः इति 22 तत्र वर्तन्ते। 22 वर्तन्ते, 22 एते। अत्र पाठे पश्यन्तु, तत्र एकत्र अवधानं दातव्यम् इदानीं भवति। कुत्र इत्युक्ते दुस् दुर् निस्सनिर् दुस् दुर् इति नाम चत्वारः एतादृशाः सन्ति। तत्र द्वयोः नाम निस् निर् निस् अनन्तरं निर् दुस् दुर् इति वर्तते। तत्र सान्तः पाठोऽपि अस्ति, रान्तोऽपि पाठः वर्तते। निस् दुस् इति सान्तः, अनन्तरं निर् दुर् इति रान्तः पाठः। किमर्थं तादृशः पाठः आश्रयणीयः इति प्रश्नः अत्र वर्तते। कुतः इत्युक्तौ यदा निस् दुस् इति प्रयुज्यते तदानीं ससुषोरुः इत्यादि रुत्वं कर्तुं शक्यते। एवं तर्हि रुत्वेन पुनः तत्र रेफः आगच्छति सकारस्य स्थाने, तर्हि निर् दुर् इत्येव भविष्यति। किमर्थं तथा पुनः निर् दुर् इति पृथक् पाठः इत्युक्ते सूत्रमेकं वर्तते उपसर्गस्य अयतौ इति। किं तत्? उपसर्गस्य अयतौ नाम अयगतौ इति धातोः विक्षिपो धातुनिर्देशे इति अयति इत्यस्य सप्तमी। नाम अयगतौ इति धातुः यदा परत्वेन भवति तदा उपसर्गस्य अवयवः यः रेफः तस्य लकारः विधीयते। एवं तर्हि उपसर्गस्य अवयवः यः रेफः तस्य लकारः विधीयते। तर्हि नाम निस् अयते दुस् अयते इत्यवस्थायां ससुषोरुः इति रुत्वं क्रियते, निरयते दुरयते इति भवति रूपं। तत्र लत्वं कुतो न इत्युक्ते उपसर्गस्य अयतौ इति सूत्रं पूर्वमस्ति, ससुषोरुः इति सूत्रम् अनन्तरं वर्तते त्रिपाद्यां। तर्हि त्रिपाद्यामपि पूर्वं प्रति परमसिद्धं भवति इति हेतोः यदा लत्वं कर्तव्यं लत्वदृष्ट्या, यतोहि उपसर्गस्य अयतौ इति सूत्रं भवति 8 to 19, ससुषोरुः इति भवति 8 to 66 इति। तर्हि उपसर्गस्य अयतौ इति सूत्रस्य नाम यदा कार्यं कर्तव्यं तत् कर्तव्यं नाम लत्वे कर्तव्ये ससुषोरुः इति रुत्वम् असिद्धं स्यात्, नाम तत् शास्त्रदृष्ट्या इदं शास्त्रम् असिद्धं। तर्हि तत्र रेफः नैव दृश्यते, सकारः एव दृश्यते इति लत्वं न भवति इति। अपेक्षते च निलयते दुलयते इत्यपि रूपम् अपेक्षते।
तर्हि तदर्थमेव उच्यते निर् दुर् इति। तत्र लत्वं सिद्ध्यति। तस्मात् निरयते दुरयते निलयते दुलयते इति रूपद्वयं तत्र सिद्ध्यति। पश्यन्तु अत्र एतत् उपसर्गस्य यदौ 8 to 19 रेफस्य लत्वमनेन विधीयते। निस् दुस् अत्र रुत्वं सशुरोरुः इति रुत्वं। तर्हि ऋ इत्येव भवति अयते इति। निरयते दुरयते इत्येव रूपं। सशुरोरुः इति 8 to 66 वर्तते। अतः एतत् सूत्रम् एतत् शास्त्रम् उपसर्गस्य एव इति शास्त्रदृष्ट्या सिद्धं। तर्हि अत्र रेफः न भवति, नाम भवति चेदपि रेफः न दृश्यते तत् शास्त्रदृष्ट्या। केवलं तत्र सकार एव दृश्यते। अतः तत्र लत्वं नास्ति। यतोहि लत्वं तावत् रेफस्य विधीयते। निर् दुर् इत्यत्र तु निर् अयते दुर् अयते निलयते दुलयते इत्यत्र लत्वं भविष्यति इति वर्तते। अयमेकः विषयः अत्र आसीत्। इदानीं निपातविषये चर्चा वर्तते किल, निपातसंज्ञा उक्ता इत्यादि। तर्हि न इति निपातः, वा इति निपातः अपि वर्तते। वा इति विकल्पार्थकः, न इति निषेधार्थकः इति। तर्हि तस्मिन् प्रसङ्गे कथयति, सूत्रमारभते नवेति विभाषा इति। तत्र अत्र सूत्रे न वा इति शब्दयोः प्रयोगः वर्तते, नाम न वा इति निपातयोः। तर्हि विभाषा इति वर्तते। विभाषा संज्ञा इति खलु उच्यते प्रकृते। वस्तुतः लोके यद्यपि कार्यम् इदानीं जलमानय इत्युच्यते चेत् जल इति शब्दं न कश्चित् आनयति, अपि तु जलरूपद्रव्यं यद्वर्तते तदानयति इति किल। परन्तु शास्त्रे शब्दशास्त्रमिदम्। इदानीं राज्ञो यत् राजश्वशुराद्यत् अग्निकलिभ्यां ढक् वक्तव्यः इत्यादि रीत्या उच्यते चेत् अग्निशब्दात् विधीयमानः ढक् प्रत्ययः शब्दात् एव भवति, न तु तदर्थात्, नाम पदार्थात्। अग्निः इति अङ्गारादिकं यत् नाम तस्य पदार्थः वर्तते अग्निवाच्यः, तस्मात् तु प्रत्ययः न भवति लोके। एवं तर्हि तद्दृष्ट्या स्वं रूपं शब्दस्य शब्दसंज्ञा इति सूत्रेण तदुच्यते। शास्त्रे शब्दस्य स्वं रूपं संज्ञी, नाम तस्यैव संज्ञा विधीयते। एवं शब्दशास्त्रे या संज्ञा तां विना इति वर्तते। तत् सूत्रम् अग्रे पठ्यते। नाम अत्र तस्य प्रसङ्गः आगच्छति इति हेतोः एतस्मात् परं तत् सूत्रं पठ्यते। तर्हि नवेति विभाषा इति सूत्रं यदारब्धं तत्र न वा इति प्रसङ्गः निपातस्य आगतः। तर्हि न वा इत्यनयोः विभाषा संज्ञा भवति वा? नाम शब्दयोः संज्ञा स्यात् शब्दशास्त्रे शब्दस्य प्राधान्यमिति हेतोः। यद्यपि लोके कार्यम् अर्थतः जायते, परन्तु शब्दशास्त्रे शब्दादेव किल इति। अतः अत्र किमित्युक्ते न वा इति अनयोः विभाषा संज्ञा भवति यदि इति उच्येत, तर्हि यत्र विभाषाश्वेः इत्यादिषु विभाषा इति पदं दृश्यते तत्र न वा शब्दौ, न शब्दः वा शब्दश्च आदेशत्वेन स्यादाम्, आदेशरूपेण प्रवर्तेते इति दोषः प्रसक्तः भवति। तर्हि तद्दोषवारणाय किं कर्तव्यं? मध्ये इति शब्दः आनीतः। एवम् इति शब्दः किं करोति? इति शब्दः पदार्थविपर्यासकृत् भवति, पदार्थं विपर्यस्यति। नाम इदानीं न इति शब्दः तत्र गृहीतः, तर्हि शब्दस्य संज्ञा तत्र न भवति। तस्य यः अर्थः नाम विपरिणामं करोति, शब्दस्य अर्थपरतया विपर्यासं करोति, नाम न इति शब्दस्य यः अर्थः निषेधः, वा इति शब्दस्य यः अर्थः विकल्पः, अनयोः निषेधविकल्पयोः विभाषा संज्ञा भवति इत्युच्यते। अनयोः निषेधविकल्पयोः विभाषा संज्ञा भवति इत्युच्यते। एवम् इति शब्दबलात् यत् लभ्यते वस्तुतः, यतोहि इति शब्दः पदार्थविपर्यासकृत् इति उच्यते।
अन्यथा किं स्यात् न वा इति शब्दौ आदेशौ स्यादाम् यत्र विभाषा इति पदं दृश्यते तादृशसूत्रेषु विभाषाश्वे इत्यादिषु इति अत्र वर्तते। तर्हि न वा इति विभाषा इति अस्ति किल, इति शब्दस्य उभयत्र अनुवादः आसीत् न इति वा इति। तर्हि न इति इत्यनेन यः अर्थः निषेधः, अनन्तरं वा इति शब्देन यः अर्थः उच्यते विकल्पः इति निषेधविकल्पयोः विभाषा संज्ञा। किमर्थम् इदं सूत्रं संज्ञायाः प्रयोजनम् इति इदानीं ध्रुवजी पृच्छति। तथैव कौमुदीकारस्य मनसि अपि वर्तते। किमित्युक्ते निषेधविकल्पयोः विभाषा संज्ञा अत्र शास्त्रे क्रियते। विकल्पः इति विभाषा इत्युक्ते विकल्पः लोके गृह्यते। मेध्यो पशुरनड्वान् विभाषितः इति। मेध्यो पशुः अनड्वान् विभाषितः इत्यत्र विभाषित इत्यस्य विकल्प इत्येव अर्थः स्वीक्रियते। निषेधात्मकः अर्थः कुत्रचित् नागच्छति। एवं कुतः सः अर्थः तत्र अन्तर्भूतः इति। विकल्पः इत्युक्ते इदानीं यथा अस्माभिः उच्यते अनचि च अचः परस्य यरः द्वे वा स्तः विकल्पेन स्तः इति। तम एकवारं द्वित्वं भवति एकवारं न भवति इति अंशोऽपि तत्रैव आगच्छति विकल्पे इति। तर्हि किमर्थम् इदं सूत्रम्? एवं निषेधविकल्पयोः तत्र उदाहरणत्वेन श्वः एतत् यतोहि तत्र प्रक्रिया काचित् वर्तते तत् श्वः प्रदर्शयिष्यामि निषेधविकल्पयो रङ्गप्रियन् स्वामी। ततः प्राक्तन इदानीं सोपानं नाम पीठिकारूपेण भवतां कृते इदानीम् उच्यते। किमित्युक्ते यथा तत्र निषेधविकल्पयोः विभाषा संज्ञा भवति इत्युक्तं। नाम विभाषा वा अन्यत्रस्यामिति यानि पदानि तत्र उच्यन्ते तत्र निषेधविकल्प इति निषेधमुखेन विधिमुखेन वा प्रवृत्तिः तद्रीत्या। तर्हि कुत्र अस्य सूत्रस्य उपयोगः इति प्रश्नः जायते। तत्र विभाषा त्रिप्रकारिका भवति। त्रिविधा विभाषा, प्राप्तविभाषा, अप्राप्तविभाषा, उभयत्र विभाषा इति। का नाम प्राप्तविभाषा इत्युक्ते यत्र विधिः प्राप्तः नाम भवनांशः यत्र वर्तते विधीयते तत्र विधानांशे एव विधेयांशे एव विकल्पः उच्यते। एवं प्राप्तविभाषा इति। यत्र तु निषेधः एव वर्तते प्राप्तिः नास्ति तत्र विभाषा तादृशस्थलेषु विभाषा आरभ्यते सा अप्राप्तविभाषा इति। अप्राप्ते विभाषा आरभ्यते। तत्र तु प्राप्ते विभाषा आरब्धा प्राप्तविभाषा, अत्र अप्राप्ते विभाषा आरब्धा। उभयत्र विभाषा नाम किं? कस्मिंश्चित् नाम एकस्मिन् अंशे प्राप्नोति एकस्मिन् अंशे न प्राप्नोति। एवं तद् उभयत्र विभाषा इति उच्यते। अतः यथा भोराजन्यविषां वेदिवाच्यमिति वार्तिकम् आगच्छति तत्र प्रत्यभिवादे अशूद्रे इति सूत्रे अशूद्रे इति पर्युदासात् किं ज्ञायते? शूद्रभिन्नाः सर्वेपि गृह्यन्ते। एवम् अनन्तरं वार्तिकमस्ति भोराजन्यविषां वेति वाच्यं। भो शब्दविषये प्राप्तिः नासीत्। राजन्यविषाम् इति पक्षे तु प्राप्तिः वर्तते यतो अशूद्रे इति पर्युदासादेव तद् लब्धम्। तर्हि एकस्मिन् अंशे भो इत्यस्मिन् अंशे अप्राप्तिः अन्यस्मिन् अंशे प्राप्तिः तत्र विभाषा आरब्धा उभयत्र विभाषा इति। बहुत्र उदाहरणानि आगमिष्यन्ति। तत्र श्वः एतदपि प्रदर्शयिष्यामि कुत्र नाम विभाषाश्वे इत्यादिकं कथं तत्र वर्णनं कर्तव्यम् इति। किमर्थं तत्र प्राप्तविभाषा सन्दर्भे इदं सूत्रं न प्रवर्तते? तत्र विध्यनर्थ विधेः अनर्हत्वमेव अस्ति। तत्र विधानम् अस्ति। अप्राप्तविभाषा विषयेपि नास्य उपयोगः। उभयत्र विभाषायामेव अस्य उपयोगः भवति इति सूच्यते। अतएव निषेधविकल्पयोः विभाषा संज्ञा इति वक्तव्यम् इति वर्तते। एवं तर्हि त्रिविधाया विभाषा भवति।
तत्र उभयत्र विभाषार्थमिदं सूत्रं भवति इति। लौकिकदृष्ट्या पश्यामः चेत् लोके तावत् विभाषाशब्देन विकल्पः इत्येव उच्यते। एतस्य स्थाने एतत् कुर्यात् इति विकल्पः। विकल्पस्य इदानीं पश्यन्तु, यद्यपि अस्माभिः शास्त्रे किम् उक्तं, विकल्पे एकवारं द्वित्वं भवति, एकवारं न भवति, निषेधांशोऽपि अस्ति, विधेयांशोऽपि अस्ति, एवं। परन्तु इदानीं भवतां परीक्षायां चत्वारः विकल्पाः भवन्ति, ए बि सि डि, अकारः आकारः इकारः ईकारः। कथमः अत्र साधीयान् भवति विकल्पः इत्युक्ते एकः खलु चिन्त्य, अन्ये न सन्ति इति। एकस्य चयनं क्रियते, इदं वा तदेकं, तावदेव खलु विकल्पः इत्युक्ते। अथवा एवं मन्यतां, भवतां हस्ते पदार्थद्वयं दीयते, इदं वा स्वीक्रियताम् इदं वा स्वीक्रियतां, विकल्पः तादृशरीत्या उच्यते। नाम विभाषा इत्यनेन विकल्पः तथा उच्यते। इदं भुज्यते चेत् इदं न भुज्यते इति अर्थस्तु तत्रापि आगच्छति। एवञ्च तावानेव अर्थः यदि स्यात् तर्हि सूत्रस्य प्रयोजनं किम् इत्युक्ते, उभयत्र विभाषार्थम् इदं सूत्रं भवति। बहुलम् इति भिन्नं। बहुलम् इत्युक्ते क्वचित् प्रवृत्तिः, क्वचित् अप्रवृत्तिः, क्वचित् विभाषा, क्वचित् अन्यदेव। तत्र विभाषा इत्यपि अस्ति। क्वचित् प्रवृत्तिर्भवति, क्वचित् प्रवृत्तिः नैव भवति, क्वचित् विभाषा भवति, क्वचित् अन्यदेव भवति किमपि। यदि बाहुलकं शास्त्रविदः वदन्ति इत्यादिरीत्या वर्तते। तद् बाहुलकम् इति तद् बहुलास्त्रं तद् भिन्नमेव। बाहुलकं विभाषा इत्यतः भिन्न एव, तद् विभाषा इत्यस्यापि ग्रहणमस्ति किल। एवञ्च प्रकृते किम् आयातं, नवेति विभाषा इत्यत्र निषेधविकल्पयोः। नाम न इत्यस्य यः अर्थः निषेधः, वा इत्यस्य यः अर्थः विकल्पः, तयोः विभाषा संज्ञा भवति, निषेधविकल्पयोः एवं। कथमयम् अर्थः इत्युक्ते, इत् इति शब्द, इति शब्दः यः वर्तते पदार्थविपर्यासकृत् इति उच्यते। इति शब्दः तेन किं भवति, प्रकृते शब्दः प्रयुक्तः, न इति, वा इति शब्दश्च प्रयुक्तः, शब्दद्वयस्य अर्थे विपर्यासं करोति। एवं अर्थस्य व्याख्या, अर्थस्य संज्ञा अत्र क्रियते इति तदर्थम् इति शब्दः वर्तते। तस्मादिदं लब्धम् इति। एवं पुनः इदानीं संग्रहेण कथयामि, यतोहि तत्र यानि उदाहरणानि सन्ति दीर्घानि वर्तन्ते, तत्र समयः अपेक्षते। तत्तु श्वः प्रतिपादयिष्यामि। नाम प्राप्तविभाषायाः उदाहरणम्, अप्राप्तविभाषायाः उदाहरणम्, उभयत्र विभाषायाः उदाहरणं, तत्र अस्य कथम् उपयोगः इति तत्सर्वं वक्ष्यामि। एवं तर्हि इदानीं कुतः अस्माभिः आरब्धं, प्राग्ग्रीश्वरान् निपाताः, ततः अस्माभिः आरब्धं। प्राग्ग्रीश्वरान् निपाता, प्राग् ईश्वरात् निपाताः इति छेदः आसीत्। तत्र रीश्वरात् इति रेफविशिष्टस्य निर्देशः किमर्थः इति प्रश्नः आगतः। अधिरीश्वरे इति सूत्रे रीश्वर इति वर्तते, तस्य नाम एकदेशस्य अनुकरणं तत्र कृतम्। अनुकरणत्वात् तत्र साधुत्वमपि उच्यते शब्दस्य। तर्हि तावत्पर्यन्तम् अवधिः अस्य वर्तते सूत्रस्य, तद्वक्तुं नाम ततः प्राक् निपाताः अधिक्रियन्ते इति, निपाताः इति अधिक्रियते इति वक्तुं तत्र ईश्वर इत्यस्य एकदेशस्य अनुकरणं कृतम्। अधिरीश्वरे इति सूत्रे यः एकदेशः वर्तते तस्य। तर्हि तस्य अपेक्षा अस्ति वा, ईश्वर इति वक्तुं शक्यमासीत्। प्राग्ग्रीश्वरान् इति, प्रागीश्वरान् निपाताः इति वक्तुं शक्यमासीत्। किमर्थं तथा इत्युक्तौ, ईश्वरे तो सुङ्कसुनो इति तृतीयाध्याये सूत्रं वर्तते। तावत्पर्यन्तम् अस्य अवधित्वं मा भूत् इति वारणाय उक्तं। परन्तु प्रथमाधिकरणे कारणाभावस्य अन्यायत्वादिति नियमानुसारेण प्रथमस्य नाम अधिरीश्वरे इति सूत्रस्य अतिक्रमणे त्यागे तत्र कारणं किमपि नास्ति प्रबलम्। अतः कारणाभावस्य अन्यायत्वात् न्यायोपेतं तन्न भवति इति हेतोः तत् त्यक्त्वा अग्रे गन्तुं न शक्यते। तावत्पर्यन्तमेव अवधिः अस्य निश्चीयते। अतः तदा उच्यते चेत् रेफविशिष्टस्य ग्रहणं
स्पष्टप्रतिपत्तये इत्येव। अस्तु तर्हि निपाताः इति अधिक्रियन्ते, निपाताः इति यदि अधिक्रियते उत्तरसूत्रेषु, तस्य नाम निपात इति संज्ञा केन सूत्रेण इत्युच्यते। तर्हि झट् इति सूत्रम् आनयति दीक्षितः। चादयो सत्त्वे, तत्र च आदि येषां ते चादयः नाम गणः कश्चन वर्तते, चादिगणः, तस्य सर्वे नाम तत्र पठितानां सर्वेषां शब्दानां निपातसंज्ञा भवति, परन्तु केषाम् अद्रव्यार्थानाम् असत्त्वे, सत्त्वशब्देन द्रव्यमुच्यते लिङ्गसङ्ख्याकारकान्वितः द्रव्यं, तर्हि सत्त्वं नाम द्रव्यं लिङ्गसङ्ख्याकारकान्वितं। न सत्त्वम् असत्त्वं तस्मिन् असत्त्वे विद्यमानाः नाम अद्रव्यार्थे विद्यमान अर्थपर्यन्तं तत्र अर्थः नेयः। द्रव्ये विद्यमानः च शब्दः इति न भवति, तस्मिन् अर्थे विद्यमानः च शब्दः इति। एवञ्च अद्रव्यार्थाः चादयः निपातसंज्ञा स्युः, प्रादयोऽपि तथा। अद्रव्यार्थाः ये प्रादयः तेषां निपातसंज्ञा भवति। ततः प्रादीनाम् उपसर्गसंज्ञा गतिसंज्ञा च समुच्चीयते इति कदा क्रियायोगे। अतः सूत्रद्वयं युगपद् उपसर्गा क्रियायोगे गतिश्च, प्रादयः क्रियायोगे उपसर्गसंज्ञका भवन्ति गतिसंज्ञकाश्च इत्युक्त्वा के ते प्रादयः इति प्रश्ने प्र परा अपसम अनु अवनिस निरदुस दुर्वियाङ्नि अधि अभियति सु उत अभि प्रतिपरि उप इति एते प्रादयः इति तत्र 22 वर्तन्ते। तेषां पाठः अपि तत्र निर्दिष्टः। तत्र पाठे निस् निर दुस् दुर् इति पृथक् पाठः नाम सान्तरान्तयोः पृथक् पाठः वर्तते। किमर्थं तथा इत्युक्ते उपसर्गस्य यतौ इति सूत्रं यद् वर्तते तेन सूत्रेण अयगतौ इति धातु यदा परत्वेन प्रयुज्यते तदानीम् उपसर्गस्थस्य रेफस्य नाम उपसर्गस्य अवयवः रेफः तस्य लत्वं विधीयते। तर्हि निस् दुस् इत्यत्र सशुषोरुः इति रुत्वं क्रियते चेत् रेफः वर्तते किल। किमर्थं तथा पाठः तादृशस्थले इत्युक्ते रेफविशिष्टस्य पाठः किमर्थः इत्युक्ते कथयति उपसर्गस्य यतौ इति सूत्रदृष्ट्या सशुषोरुः इति सूत्रम् अनन्तरं वर्तते तदसिद्धं भवति। अतः तदसिद्धं भवति इति हेतोः तत्सूत्रदृष्ट्या तदसिद्धं भवति शास्त्रम्। अतः तत्र सकार एव दृश्यते न तु रेफः, अतः तस्य लत्वं न शक्यते। तर्हि निरयते दुरयते इति रूपं तत्र भवति। अपेक्षते तु द्वितीयमपि रूपं निलयते दुलयते, तदर्थं निर् दुर् इति रेफान्तस्यापि रेफविशिष्टस्यापि पाठः तत्र वर्तते इति समाहितं। ततः परं नवेति विभाषा इति सूत्रे स्वं रूपं शब्दस्य शब्दसंज्ञा इति शास्त्रम् अनन्तरम् आगच्छति, तत्र उच्यते प्रसङ्गः, तस्यैव प्रसङ्गः इतः परं भवति। तर्हि शब्दशास्त्रे शब्दस्य स्वं रूपं संज्ञे भवति, तर्हि न वा इत्यनयोरेव संज्ञा स्यात् किल, परन्तु नैव प्रकृते तावत् अर्थस्य संज्ञा विधेया। अन्यथा न वा इति शब्दौ विभाषा संज्ञां प्राप्य आदेशत्वेन यत्र यत्र विभाषा इति पदं श्रूयते सूत्रेषु तत्र आदेशत्वेन स्याताम् इति क्लेशः भवति इति हेतोः इति शब्दः तत्र पाणिनिना पठितः। इति शब्दः पदार्थविपर्यासकृत् भवति इति न इति शब्दस्य यः अर्थः भवति तावत्पर्यन्तम् अर्थं वर्णयति। नाम पदार्थं विपर्यस्यते, तर्हि पदार्थस्य विपर्यासः क्रियते, तर्हि प्रकृते न इति शब्दः भवति, विपर्यासः क्रियते अर्थः इति लभ्यते। तर्हि न इत्यस्य यः अर्थः निषेधः, वा इत्यस्य यो अर्थः विकल्पः, तयोः निषेधविकल्पयोः विभाषा संज्ञा भवति इति तत्र उक्तम्। अनन्तरं किमर्थम् इत्युक्ते लोके तावत् मेध्यो पशुरनड्वान् विशेषः इति पुनर्द्वान् विभाषितः इति विभाषा इत्यनेन केवलं विकल्पः उच्यते। तर्हि अत्र तु निषेधविकल्पयोः उभयोरपि संज्ञा अपेक्षिता इति कारणात्, यतोहि तत्र केनचित् पृष्टं किल निषेधविकल्पयोः तत्र भेदः इत्युक्ते निषेधः इत्युक्ते साक्षात् निषेधः इत्येव उच्यते, एतद् न कर्तव्यम् इत्युक्ते नैव। विकल्पः इत्युक्ते एकवारं कर्तुं शक्यते एकवारं न इति।
लाक्डौन् मध्ये एकवारं गन्तुं शक्यते इति विकल्पः प्रदर्शितः खलु 6 to 9 किमपि स्वीकृतं गन्तव्यं तर्हि लाक्डौन् मध्ये प्रातःकाले तथा यदि कर्फ्यू भवति चेत् बहिर्नागन्तव्यम् इति निषेधः उच्यते भेदः अस्ति वा न वा अस्ति किल तदेव उच्यते लाक्डौन् कर्फ्यू अनयोः अयमेव भेदः कर्फ्यू इत्युक्ते कथमपि पादमपि बहिः नैव स्थापयितुं शक्यते पादोऽपि तत्र बहिः स्थापयितुं न शक्यते कर्फ्यू मध्ये लाक्डौन् मध्ये प्रतिदिनं गत्वा अस्माभिः दैनन्दिनवस्तूनि यानि वर्तन्ते आनेतुं शक्यन्ते विकल्पः तत्र वर्तते कः विकल्पः 6 to 9 गन्तुं शक्यते ततः परं न गन्तव्यम् तर्हि निषेधः यद्यपि तत्रापि परन्तु आदर्शरीत्या नास्ति इति निषेधविकल्पयोः भेदः अनन्तरं तर्हि निषेधविकल्पयोः विभाषा संज्ञा कर्तव्या कुत्र अस्य उपयोगः सूत्रस्य इत्युक्ते तत्र उपयोगः कुत्र भवति नाम प्राप्तविभाषा अप्राप्तविभाषा उभयत्र इति त्रिविधा विभाषाया भवति तत्र उभयत्र विभाषांशे एव यतोहि तत्र क्वचिदंशे एकस्मिन् अंशे प्राप्तिः एकस्मिन् अंशे अप्राप्तिः इति तादृशं वर्तते तदानीं विकल्पः आरभ्यते इति तत्र अस्य उपयोगः प्राप्तविभाषा संदर्भे अप्राप्तविभाषा संदर्भे च अस्य सूत्रस्य उपयोगः नास्ति एतत् सर्वं श्वः विस्तरेण प्रतिपादयामः सोदाहरणं तथा तदानीं ज्ञास्यते इदानीं तत्र किं तत्र प्रश्नः कः तस्मिन् उदाहरणे कः विकल्पः कः निषेधः इदानीं लाक्डौन् इत्युक्ते विकल्पः भवति तत्र निषेधः नास्ति निषेधः अर्थात् गम्यते तत्र अर्थतः तत्र आगच्छति कथम् इत्युक्ते 6 to 9 बहिर्गन्तुं शक्यते ततः परं न गन्तव्यम् इत्यर्थः तत्र अर्थतः लभ्यते तत्र एकः विकल्पः त्यक्तः बहिर्गन्तुं शक्यते वा इत्युक्ते आम् कर्फ्यू इत्युक्ते यू शुड नॉट लीव योर होम यू मस्ट बी इनसाइड योर होम इति तदेव खलु उच्यते तत्रैव भवितव्यम् इति बहिरागन्तुं न शक्यते इति साक्षात् निषेधः इति निषेधस्य अयम् अर्थः भवति तथा स्पष्टं जातमिति मन्ये एवं तर्हि समानसमये श्वः तत्र उपस्थिताः भवेम एवम् अद्यतनः